सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन अधिकारी 3 दिनेभ्यः पूर्वं तेन आदेशः प्राप्तः आसीत् अविलम्बेन अन्यत् नगरं प्रति गन्तव्यम् इति। सज्जनः सः एतम् आदेशम् अङ्ग्यकरोत्। अन्यत् नगरं प्रति गमनावसरे भवन्ति एव कार्याणि बहूनि। गृहवस्तूनां बन्धनादिकं तेन स्वयम् एव कृतम्। कार्यालयस्य कोऽपि कर्मचारी तस्य साहाय्यार्थं न आगतः। 3 वर्षेभ्यः पूर्वं सः एतत् नगरं प्रति आगतः आसीत्। तदा तस्य स्वागतार्थं 10 कर्मचारिणः पुष्पमाला हस्ताः सन्तः रेल्वे स्थानके उपस्थिताः आसन्। किन्तु अद्य निर्गमनसमये न कोऽपि सहायकः। रेल्वे स्थानकं प्रति सर्वाणि वस्तूनि तेन स्वयं नीतानि। आप्रच्छन्नार्थम् अपि कोऽपि कार्यालयीयः जनः न आगतः आसीत् स्थानकं प्रति। विषादेन मनसि एव अहसत् सः अधिकारी। यानस्य प्रस्थानस्य 10 निमेषेभ्यः पूर्वं कश्चन सेवकः पुष्पमालाहस्तः सन् वेगेन स्थानकम् आगतवान्। हारम् अधिकारिणः कण्ठे समर्प्य श्रद्धया प्रणम्य सः अवदत्, क्षन्तव्यः अहं श्रीमन्, कार्यालयकार्यं समाप्य प्रस्थानसमये अल्पः विलम्बः जातः इति। अन्ये सर्वे किं कुर्वन्तः सन्ति इति अपृच्छत् अधिकारी। ते तु आगमिष्यतः अपरस्य अधिकारिणः स्वागतव्यवस्थायां निमग्नाः सन्ति। भवता किमर्थम् आगतम्? अहम् इदानीं भवतां कार्यालयस्य अधिकारी नास्मि। अधिकारः धनं वा मयि नास्ति अपि। किमेतत् उच्यते महोदय? उत्तमाधिकारित्वेन भवान् मम हृदये अस्ति एव। स्वस्य सद्गुणेन भवान् अस्मभ्यं किं किं न कृतवान्? भवतः प्रीतिः उपकारः च कथं विस्मर्येत? कदाचित् केचन विस्मृतवन्तः स्युः। स च तेषाम् अपराधः। एतत् श्रुतवतः अधिकारिणः हृदयं सुगन्धपूर्णं जातं। तेन सेवकेन प्रीत्या समर्पितायाः पुष्पमालायाः कारणतः वचनस्य कारणतः च।